राम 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 सर्वेभ्यः। परिचय प्रथम कक्ष्यार्थम् आगतेभ्यः सर्वेभ्यः हार्दं स्वागतम्। वयं प्रथमतया प्रार्थनां कुर्मः। गुरुरेव गतिः गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरो परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। ब्रवीमि संस्कृतं वाचा, ध्यायामि संस्कृतं हृदा। कुर्वे सेवाञ्च कायेन, वन्दे संस्कृतमातरम्। यो नरः संस्कृतव्योम्नि, ह्यालयं रमते मुदा। संस्कृतिं चैव संस्कारम्, विन्दते नात्र संशयः। सर्वेभ्यः स्वागतम्। यतोहि अभिनन्दनानि प्रथमतया सर्वे प्रवेशकक्ष्यां समापितवन्तः। इदानीम् अत्र द्वितीयस्तरस्य परिचयकक्ष्यार्थं स्वागतम्। अहं किञ्चित् वक्तुमिच्छामि अस्मिन् पर्यायस्य शिक्षिका कुमारी महेश्वरी भगिनी। राम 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 स्वागतं भगिनी। तस्य किरु परिचयम् इदानीं कारयामि। सा अद्वैतवेदान्तविषये PhD कुर्वन् अस्ति। तस्य संस्कृतक्षेत्रे अनुभवः बहु अस्ति। किमर्थम् इत्युक्ते सा सम्भाषणशिबिरं, वर्गं तथा शालामध्ये अपि संस्कृतं पाठितवती। इदानीं सा व्योम लिङ्ग्विस्टिक् ल्याब्स् फौण्डेशन् मध्ये लिङ्ग्विस्टिक् स्कालर् रीत्या कार्यं कुर्वन् अस्ति। भगिनी व्योमपरिवारतः हार्दं स्वागतम्। धन्यवादाः। नौ ऐ वुड् जस्ट् लैक् टु शेर् द बेसिक् गैड्लैन्स् इन् इङ्ग्लिश्। सो आन् डिमाण्ड् कोर्स्, फस्ट्लि ऐ वुड् जस्ट् से दिस् बिकास् वेन् वी हेड् लाञ्च्ड् Pravesha course, when it successfully got completed, people were overwhelmed with the course and they were waiting for this level 2 from the long time. So with all your blessings, with Bhagavan's Kripa, we have successfully launched level 2 Parichaya course. Let us make sure we will all give the same dedication for this course as well, and let us try to be till the end of the course. Okay, so to join this course, like you have joined today, you just have to open Sanskrit from home using your credentials. Once you log in the dashboard, under the course name you will see this join now button. You just have to click on this button. Sometimes the class, you might have opened the site very soon, but the join now button stays the same. So you just have to refresh the page once in a minute, okay? Then you will see join now button or the class started, it shows, okay? Do not panic, the link is not working. These problems doesn't arise in any of the courses. It's just that you have to keep refreshing the page. Then you will see this join now button for sure. Okay? You can join from
any Android device, iOS device, or from your PC or from your mobile phone, so which has an internet connection, you can join. Same procedure. You have to go to dashboard. From there only, you will have to join because we will not be sharing any Zoom link. You have, this is the only way to join the classes. Okay. Then in this Zoom platform, like all of you are aware, we will have the raise hand option. You will have the QA section. If you have any doubts or anything that you wish to ask regarding the course, you are free to use these options. And whenever, if you are supposed to be muting, unmuting, you can use this. And we request all of you to kindly use your headphones for, we suggest you that you can use your headphones for better audio quality. Okay, so I am sure most of us will know that we do have mobile application, but if there are new users, for them, it is just the exciting news that not all of us will have our laptops or PC. So we have made Sanskrit from Home available in your smartphones. You can download both in Play Store and Apple Store. All the features are similar how you use in your systems. So these are the QR codes which is there to download the apps. These QR codes are available in the website as well. You can head there and download the apps. Or if you just go to Play Store and search Sanskrit from Home, you will find our application. Another important suggestion, just for the network glitches, you can close all the unused tabs while you are attending this 1 hour session so that you know there won't be any difficulties or audio problems, nothing, so that you can use all the close all the unused tabs. For any questions, any doubts, or any suggestions, you can always reach out to us through the email or call. Like you know, it is sanskritfromhome@biomylabs.in, or the number is there. All of these details are available on our website. We request all of you to please join our WhatsApp group as well so that you will be the first one to receive all the important information. Sarvebhyam Swagatam Shubham Bhuyat. अग्रे सरामः भगिनी अस्तु भगिनि वसुधा भगिनी धन्यवादाः एकवारं पुनः एकवारं प्रार्थनां कुर्मः गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो ब्रवीमि संस्कृतं वाचा ध्यायामि संस्कृतं हृदा कुर्वे सेवान्तकायेन वन्दे संस्कृतमातरं यो नरः संस्कृतव्योम्नि ख्यालयं रमते मुदा संस्कृतिं चैव संस्कारं विन्दते नात्र संशयः आदौ कोर्स् किं किमर्थम् इत्यादि पश्यामः संस्कृतभारत्या संस्कृतं ये पठितुमिच्छन्ति ज्ञातुमिच्छन्ति तेषां कृते पत्राचारद्वारा संस्कृतमिति कश्चन प्रकल्पः आयोजितः तत्र चत्वारः स्तराः भवन्ति यथा प्रथमः स्तरः भवति प्रवेशः परिचयः शिक्षा कोविदः इति तत्र प्रवेशः प्रथमस्तरः प्रवेशस्य अनन्तरं परिचयः इति भवति यत्र इदानीम् अस्मिन्
वर्गे वयं स्मः। तत्र व्योमसंस्थाद्वारा किं क्रियते इत्युक्ते परीक्षासज्जतावर्गाः चाल्यन्ते। परीक्षा तु संस्कृतभारत्या एव क्रियन्ते, तदर्थं या सज्जता अपेक्षिता तस्य कृते वर्गाः चाल्यन्ते। यदि अत्र परिचयं समापितवन्तः, यदि शिक्षाम् अथवा कोविदं ज्ञातुम् इच्छन्ति तस्यापि पाठ्यक्रमाः अस्माकं संस्थायाम् उपलब्धाः सन्ति, शिक्षाकोविदः इत्येव। सम्प्रति परिचयवर्गे वयं स्मः, सर्वेषां हार्दं स्वागतम्। तत्र परिचयवर्गे देर् आर् 12 क्लासस्, 12 लेसन्स् इन् परिचय कोर्स्, परिचयपाठ्यक्रमे। सो किं किम् अस्ति तत्र, प्रत्येकं पाठे अपि भाषाभ्यासः, सन्धिः, पदसङ्ग्रहः, अन्वयक्रमः, अनुवादपद्धतिः, काव्यकथा, काव्यकथायां रघुवंशस्य केचन प्रसङ्गाः एवं सन्ति, चाटुश्लोकः, समस्या, सुभाषितम्, उक्तयः, व्यावहारिकशब्दावली, एवं सङ्ग्राह्यविषयाः इति, एवं प्रकल्पः परिचयस्य, परिचयपाठ्यक्रमस्य वर्तते। तत्र व्यावहारिकशब्दावली पुनः सङ्ग्राह्यविषयाः, एते विषयाः अत्र प्रति परीक्षासज्जतावर्गे विशेषरूपेण न पाठ्यन्ते। यदि अपेक्षते तर्हि एका आवलिः, लिस्ट् एकं प्रेजेण्टेशन् मध्ये कृत्वा तत्र पोर्टल् मध्ये अप्लोड् क्रियते। यदि संशयाः सन्ति कदाचित् एवं डिस्कस् कर्तुं शक्नुमः, चर्चां कर्तुं शक्नुमः। एवमेव चाटुश्लोकः, समस्या, सुभाषितम्, उक्तयः, व्यावहारिकशब्दावली, सङ्ग्राह्यविषयाः, एते स्मर्तव्याः भवन्ति। कदाचित् परीक्षायां श्लोकं कमपि अथवा सुभाषितं किमपि दत्त्वा अस्य विवरणं करोतु, पदपदार्थं विवृणुत इति, एवं प्रश्नाः सम्भवन्ति। अतः आदौ एतेषां कण्ठपाठं कुर्मः, ततः परं वयं कथम् अर्थादिकं वयं ज्ञातुं शक्नुमः। अपि च इदानीं यथा पाठ्यक्रमे अस्ति तेन रूपेण एव पाठाः न क्रियन्ते। तत्र इदानीं भाषाभ्यासं करोमि, अनन्तरम् एवं सन्धयः, पुनः अन्वयक्रमः, अनुवादपद्धतिः, एवम् अनेन क्रमेण कदाचित् पाठरीत्या एव न भवति इत्येकं वक्तुम् इच्छामि। इदानीं परिचयः इति प्रवेशात् पूर्वं, प्रवेशे किं किं पठितवन्तः इति एकवारं स्मरामः। तत्र नामपदं, क्रियापदं, वर्णोच्चारणं कथं करणीयमिति ज्ञातवन्तः, वर्णमाला अपि ज्ञाता, शब्दरूपाणि, कदाचित् किं बहवः शब्दाः तत्र अधीताः, तेषां किञ्चित् पुनस्मारणमेव करोमि, धातुरूपाणि, वाक्यरचना, अव्ययानि ज्ञातानि, कृदन्तरूपाणि अपि ज्ञातवन्तः। तत्र शब्देषु एते अकारान्तपुल्लिङ्गनपुंसकशब्दाः, आकारान्त ईकारान्तस्त्रीलिङ्गशब्दाः, अस्मद्युष्मत् शब्दाः, शब्दौ तत् शब्दः त्रिषु लिङ्गेषु, एतत् शब्दः त्रिषु लिङ्गेषु, एते शब्दाः सर्वदा स्मरणीयाः भवन्ति। यतोहि एतेषां शब्दाधारेण एव कदाचित् अन्यान् शब्दानपि वयं ज्ञातुं शक्नुमः। इदानीम् आदौ ये नूतनतया प्रविष्टाः अथवा ये शब्दरूपान् न जानन्ति तेषाम् अभ्यासार्थं पुनः ये पठितवन्तः तेषां पुनरावर्तनं भवतु इति शब्दरूपाणि वयम् अभ्यासं कुर्मः।
अहं पाठयामि कोऽपि अनुवक्तुम् इच्छति चेत् हस्तम् उत्तोलयतु यु केन् रेज़् योर् हेण्ड् कृष्णमूर्तिमहोदयः नमो अनुवदति नमो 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 भगिनि नमो नमः अकारान्त पुल्लिङ्गशब्द अहं रामशब्दः वाचयामि अहं वाचयामि ओके महोदय अनन्तरम् अनुवदति अकारान्तः पुल्लिङ्गः रामशब्दः अकारान्तः पुल्लिङ्गः रामशब्दः रामः रामौ रामाः रामः रामौ रामाः हे राम हे रामौ हे रामाः हे राम हे रामौ हे रामाः रामं रामौ रामान् रामं रामौ रामान् रामेण रामाभ्यां रामैः रामेण रामाभ्यां रामैः रामाय रामाभ्यां रामेभ्यः रामाय रामाभ्यां रामेभ्यः रामात् रामाभ्यां रामेभ्यः रामात् रामाभ्यां रामेभ्यः रामस्य रामयोः रामाणाम् रामस्य रामयोः रामाणाम् रामे रामयोः रामेषु रामे रामयोः रामेषु धन्यवादः महोदय एवं हरशब्दः स्मरशब्दः शरशब्दः कृष्णः इत्यादिशब्दाः भवन्ति तत्र एवम् एवमेव अकारान्तपुल्लिङ्गशब्दः तेषामपि शब्दचालनम् अनेनरूपेण भवति प्रेमा भगिनी राम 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 श्रूयते वा अनुवदतु आकारान्तस्त्रीलिङ्गः मालाशब्दः आकारान्तस्त्रीलिङ्गः मालाशब्दः माला माले मालाः माला माले मालाः हे माले माला हे माले हे मालाः हे माले हे माले हे मालाः मालां माले मालाः मालया मालाभ्यां मालाभिः मालया मालायै मालाभ्यां मालाभ्यः मालायै मालाभ्यां मालायाः मालाभ्यां मालाभ्यः मालायाः मालाभ्यां मालायाः मालयोः मालानाम् मालायां मालयोः मालासु धन्यवादः एवं रमाशब्दः सीताशब्दः क्षमाशब्दः आकारान्तस्त्रीलिङ्गशब्दाः ये सन्ति तेषामपि एवमेव भवति अग्रे नपुंसकलिङ्गं लिङ्गशब्दम् एकं पठामः फणिमहोदय राम राम अकारान्तनपुंसकलिङ्गः फलशब्दः अकारान्तः नपुंसकलिङ्गः फलशब्दः फलं फले फलानि फलं फले फलानि हे फल हे फले हे फलानि हे फल हे फले हे फलानि फलं फले फलानि फलं फले फलानि फलेन फलाभ्यां फलैः फले फलेन फलाभ्यां फलैः फलाय फलाभ्यां फलेभ्यः फलाय फलाभ्यां फलेभ्यः फलात् फलाभ्यां फलेभ्यः
फलात् फलाभ्याम् फलेभ्यः फलस्य फलयोः फलानां फलस्य फलयोः फलानां फले फलयोः फलेषु फले फलयोः फलेषु। धन्यवादाः। एवम् अत्र कीपिङ्ग् एरर् अस्ति, समीकरोमि। ज्ञानशब्दः, वनशब्दः, धनशब्दः, पुस्तकम् इत्यादि एवं नपुंसकलिङ्गशब्दाः एवं भवन्ति। अद्य एतेषां त्रयाणां पुनःस्मरणं भवतु। अग्रे एवम् अग्रिमासु कक्ष्यासु अन्यान् पठिष्यामः। इदानीं धातुरूपाणि, तत्र बहवः धातवः प्रवेशे अस्माभिः पठिताः। अद्य पठ, वन्द् इत्येतयोः धात्वोः रूपाणि अभ्यासं कुर्मः। श्रीलता भगिनी अनुवदतु। पठ धातोः, पठ धातोः लट्लकारपरस्मैपदरूपाणि, लट्लकारपरस्मैपदरूपाणि, पठति पठतः पठन्ति, पठति पठतः पठन्ति, पठसि पठ पठथ, पठसि पठतः पठथ, पठामि पठावः पठामः, पठामि पठावः पठामः। धन्यवादाः। एवं लिख, क्रीड, हस इत्यादीनां धातूनामपि रूपाणि भवन्ति। लिखति लिखतः लिखन्ति, लिखसि लिखतः लिखथ, लिखामि लिखावः लिखामः। एवम् अत्र प्र नम इति अस्ति, तस्यापि एवमेव रूपाणि भवति, परन्तु नम् नकारः नत्वं भवति। एतदेकं स्मरामः। एवमेव प्रविशति, अनुवदति, प्रणमति इत्येवम् एतेषां विशिष्टानां रूपाणि भवन्ति। अग्रे सुजाता भगिनी, पठ धातोः लृट्लकारपरस्मैपदरूपाणि, पठ्धातोः लकारपरस्मैपदरूपाणि, पठिष्यति पठिष्यतः पठिष्यन्ति, पठिष्यति पठिष्यतः पठिष्यन्ति, पठिष्यसि पठिष्यथः पठिष्यथ, पठिष्यसि पठिष्यथः पठिष्यथ, पठिष्यामि पठिष्यावः पठिष्यामः, पठिष्यामि पठिष्यावः पठिष्यामः। उत्तमम्। तत्र लृट्लकार इति एकं सम्यक् करणीयम्। अग्रे फणिराजमहोदयः, पठ धातोः लङ्लकारपरस्मैपदरूपाणि, पठ धातोः लड् लकार परस्मैपदरूपाणि, अपठत् अपठताम् अपठन्, अपठत् अपठताम् अपठन्, अपठः अपठतम् अपठथ, अपठः अपठतम् अपठत, अपठम् अपठाव अपठाम, अपठम् अपठाव अपठाम। उत्तमम्। धन्यवादः। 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 छाया भगिनी, हरि ओम्। हरि ओम्। पठ धातोः लोट्लकारपरस्मैपदरूपाणि, पठ धातोः लोट्लकार परस्मैपदरूपाणि, पठतु पठतात्
पठताम पठन्तु। पठतु पठतात् पठताम् पठन्तु। पठ पठतात् पठतम् पठत। पठ पठतात् पठतम् पठत। पठानि पठाव पठाम। पठानि पठाव पठाम। सम्यक्, धन्यवादाः। अग्रे वेङ्कटरमणमहोदयः। हरि ओम् भगिनी। हरि ओम्। वन्दधातोः लट्लकार आत्मनेपदरूपाणि। लट्लकार वन्दते वन्देते आत्मनेपदरूपाणि। वन्दन्ते। वन्दते वन्देते वन्दन्ते। वन्दसे वन्देथे वन्दध्वे। वन्देसि वन्दद्वे। वन्दते वन्दद्वे। वन्दसे वन्देथे वन्दध्वे। वन्दसे वन्दे वन्देते वन्दद्वे। वन्दे वन्दावहे वन्दामहे। वन्दे वन्दावहे वन्दामहे। धन्यवादः। सम्यक्, धन्यवादाः। अग्रिमं एवम् भवति जयन्त महोदयः। वन्दधातोः लृट्लकार आत्मनेपदरूपाणि। वन्दधातोः लट् लकार आत्मनेपदरूपाणि। वन्दिष्यते वन्दिष्येते वन्दिष्यन्ते। वन्दिष्यते वन्दिष्येते वन्दिष्यन्ते। वन्दिष्यसे वन्दिष्येथे वन्दिष्यध्वे। वन्दिष्यसे वन्दिष्येथे वन्दिष्यध्वे। वन्दिष्ये वन्दिष्यामहे वन्दिष्यामहे। वन्दिष्ये वन्दिष्यावहे वन्दिष्यामहे। अग्रे बिनु महोदया। हरि ओम्। हरि ओम्। वन्दधातोः लङ्लकार आत्मने रूपाणि। वन्दधातोः लङ्लकार आत्मनेपदरूपाणि। अवन्दत अवन्देताम् अवन्दन्त। अवन्तदा अवन्तेदाम् अवन्दन्ता। अवन्दथाः अवन्देथाम् अवन्दध्वम्। अवन्दथाः अवन्देधाम् अवन्दध्वम्। अवन्दे अवन्दावहि अवन्दामहि। अवन्दे अवन्दावहि अवन्दामहि। सम्यक्। थैंक यू। सञ्जीव महोदय। हरि ओम्। हरि ओम्। वन्दधातोः लोट्लकार आत्मनेपदरूपाणि। वन्धातोः लोट्लकार आत्मनेपदरूपाणि। वन्दतां वन्देतां वन्दन्ताम्। वन्दतां वन्देतां वन्दन्ताम्। वन्दस्व वन्देथां वन्दस्व वन्देथां वन्दध्वम्। वन्दध्वम्। वन्दै वन्दावहै वन्दामहै। वन्दै वन्दावहै वन्दामहै। इदानीम् अग्रिमकक्षायाः एवं शब्दः एवं धातवः इति अत्र ये दत्ताः तेषाम् अभ्यासं कृत्वा आगच्छन्तु। इदानीं प्रथमपाठस्य प्रथमः भागः भाषाभ्यासः इति। तत्र भाषाभ्यासे आदौ विशेष्यविशेषणभावः अस्ति। आदौ वाक्यानि पश्यामः। नीलः मेघः चलति। उन्नतः नारिकेलवृक्षः अस्ति।
सा चतुरा बालिका वृक्षे उत्तमं फलम् अस्ति सुन्दरं नगरं भारते अस्ति पाटलवर्णेन कश्चन शब्दाः हैलैट् कृताः सन्ति भिन्नवर्णेन सन्ति एतेषां विशेषः कः इति पश्यामः किं भवति किमर्थं ते एवं भिन्नवर्णेन सन्ति इति पश्यामः अत्र नीलः मेघः इति वाक्यं पश्यामः नीलः इति एकवचनमस्ति मेघः इत्यपि एकवचनम् एवमेव उन्नतः प्रथमवचनं नारिकेलवृक्षः इत्यपि प्रथमवचनं पुल्लिङ्गे प्रथमवचनं चतुरा स्त्रीलिङ्गे अस्ति बालिका इत्यपि स्त्रीलिङ्गशब्दः एकवच प्रथमाविभक्ति एकवचनरूपम् उत्तमं फलं सुन्दरं नगरम् एतानि अपि अकारान्तनपुंसकशब्दाः प्रथमाविभक्ति एकवचनसन्ति सर्वं समानविभक्तौ सन्ति सर्वे तत्तत् तस्मिन् वाक्ये नीलः मेघः इति समानविभक्तिः समानं लिङ्गं च वर्तते अत्र नीलः मेघः इति वाक्ये मेघः इति वयं जानीमः किमस्ति नामपदम् अस्ति तद् नामपदस्य वैशिष्ट्यं यत् बोधयति तत् विशेषणम् इति उच्यते नामपदस्य यद् बोधयति तत् विशेषणं तस्य विशेषणस्य एव यस्य विशेष्यं कथ्यते इदानीं मेघः इत्यत्र मेघः इति विशेषणमस्ति तस्य किञ्चित् विशिष्टं किञ्चित् अस्ति किं नीलः इति विशिष्टं किञ्चित् उच्यते अत्र अतः तत् विशेष्यम् इति भवति अतः यत्र विशेष्य विशेषणयोः सम्बन्धः उच्यते सः विशेष्यविशेषणभावः इति कथ्यते अग्रे कानिचन वाक्यानि पश्यामः अस्तु अत्र विशेष्यविशेषणयोः कश्चन नियमः अस्ति किम् इत्युक्ते विशेषणं यस्मिन् लिङ्गे भवति विशेष यस्मिन् वचने भवति यस्यां विभक्तौ भवति तस्मिन्नेव लिङ्गं तदेव लिङ्गं तदेव वचनं सा एव विभक्तिः अपि विशेष्यस्यापि भवेत् इति नियमः अत्र यथा पूर्वं ज्ञातवन्तः तथैव मेघः नीलः मेघः इत्यत्र एवम् अस्ति अत्र स्मरणार्थं कश्चन श्लोकः अस्ति यल्लिङ्गं यद्वचनं याच विभक्तिः विशेष्यस्य तल्लिङ्गं तद्वचनं सा च विभक्तिः विशेषणस्य इति इदं स्मर्तव्यं यतोहि कदाचित् यदि न स्मर्यते पुनः पुनः पठामः यल्लिङ्गं यद्वचनं याच विभक्तिः विशेष्यस्य तल्लिङ्गं तद्वचनं सा च विभक्तिः विशेषणस्य इति अत्र एवं कथं भवति इति ज्ञातवन्तः इदानीं लिङ्गानुसारं कथं भवति इति उत्तम इति एकं पदमस्ति तत्पदं स्त्रीलिङ्गे पुल्लिङ्गे नपुंसकलिङ्गे कथं भवति उत्तमः इति पुल्लिङ्गे उत्तमा इति स्त्रीलिङ्गे उत्तमम् इति नपुंसकलिङ्गे अस्ति तस्य एवं तस् लिङ्गानुसारं उत्तमशब्दस्यापि परिवर्तनं भवति इति अत्र ज्ञातम् अस्ति उत्तमः छात्रः उत्तमा बालिका उत्तमं पुस्तकम् एवमेव सुन्दर इति शब्दः तस्य
ಸುಂದರಃ ನಟಃ, ಸುಂದರೀ ನಟೀ, ಸುಂದರಂ ಪುಷ್ಪಂ ಇತಿ ತ್ರಿಷು ಲಿಂಗೇಷು ಸುಂದರ ಶಬ್ದಸ್ಯ ಪರಿವರ್ತನಂ ಭವತಿ ಲಿಂಗಾನುಗುಣಂ. ಏವಂ ಬಹೂನಿ ವಿಶೇಷಣಾನಿ ಸಂತಿ ಯಥಾ ಚತುರಃ, ಸ್ಥೂಲಃ, ಕೃಶಃ, ಉತ್ತಮಃ, ವಿನಯಶೀಲಃ, ಏವಂ ಬಹವಃ ಬಹೂನಿ ವಿಶೇಷಣಾನಿ ಸಂತಿ. ತೇಷಾಂ ಲಿಂಗಾನುಸಾರಂ ಅತ್ರ ಪಶ್ಯಾಮಃ. ಚತುರಃ ಇತಿ ಶಬ್ದಃ, ಚತುರಃ ಇತಿ ಪುಲ್ಲಿಂಗೆ, ಚತುರಾ ಸ್ತ್ರೀಲಿಂಗೆ, ಚತುರಂ ಇತಿ ನಪುಂಸಕಲಿಂಗೆ. ಸ್ಥೂಲಃ ಸ್ಥೂಲ ಸ್ಥೂಲಂ. ಏವಮೇವ ಕೃಷ್ಣಃ ಇತಿ ಶಬ್ದಃ ಅಸ್ತಿ. ಕೃಷ್ಣಃ ಇತಿ ವರ್ಣವಿಶೇಷಃ ಅಪಿ ಉಚ್ಯತೆ. ತಸ್ಯ ರೂಪಾಣಿ ಕಥಂ ಭವಂತಿ ಇತಿ ಶ್ರೀನಿವಾಸನ್ ಮಹೋದಯ ವದತಿ ವಾ. ಉಪರಿ ದೃಷ್ಟ್ವಾ ಇದಾನಿಂ ಸ್ಥೂಲಃ ಸ್ಥೂಲ ಸ್ಥೂಲಂ ಇತಿ ಅಸ್ತಿ. ತರ್ಹಿ ಕೃಷ್ಣ ಇತಿ ಶಬ್ದಸ್ಯ ಕಥಂ ಭವತಿ, ಶ್ರೂಯತೆ ವಾ ವಿ ಶ್ರೀನಿವಾಸನ್ ಮಹೋದಯ? ಅಸ್ತು, ಅನಂತರಂ ಅವಕಾಶಂ ದದಾಮಿ. ಸಂಕರ್ಷಣ ಮಹೋದಯ. ಹಲೋ, ಹಾ ನಮಸ್ತೆ. ಹಲೋ, ಹಾ ಶ್ರೂಯತೆ ವದತು. ಮಮ ನಾಮ ಗಾಯತ್ರಿ, ಇದಿ ದಿಸ್ ಇಸ್ ಮೈ ಸನ್ಸ್ ಅಕೌಂಟ್. ಸೊ ಅಸ್ತು ಅಸ್ತು. ಹಾ ಕೃಷ್ಣಃ ಕೃಷ್ಣಃ ಆಕಾರಂತಃ. ಹಾ ಕೃಷ್ಣ ಕೃಷ್ಣಂ. ಸಮ್ಯಕ್. ಅಗ್ರಿಮಮಪಿ ಏಕಂ ವದತು. ನೂತನ ಇತಿ ನೂತನಃ ನೂತನ ನೂತನಂ. ಸಮ್ಯಕ್. ಅತ್ರ ಏವಂ ಯೋಜಯಿತುಂ ಶಕ್ನುವಂತಿ ವಾ? ನೂತನಃ ವಿಶೇಷ್ಯಂ ಕಿಮಪಿ? ನೂತನಃ ನೂತನಃ ಇಸ್ ನ್ಯೂ, ರೈಟ್? ಹಾ ಆಮ್, ಎಸ್. ನೂತನಃ ಪುಲ್ಲಿಂಗ ಲೈಕ್ ಉತ್ ಲಿಂಗ ಶಬ್ದ ನೂತನಃ ಚಷಕಃ, ನೂತನಃ ನೂತನ ನೂತನ ಶಾಟಿಕಾಂ ಶಾಟಿಕಾ ನೂತನ ಶಾಟಿಕಾ. ಸಮ್ಯಕ್. ನೂತನಂ ಲೇಖನಿ ನೋಡಿದೆ. ನೂತನಂ ವಸ್ತ್ರಂ. ನೂತನಂ ವಸ್ತ್ರಂ. ಸಮ್ಯಕ್, ಧನ್ಯವಾದಾಃ. ಅಗ್ರಿಮಂ ಅತ್ರ ಬುದ್ಧಿಮತ್ ಇತಿ ಕಶ್ಚನ ಶಬ್ದಃ. ಅಸ್ಯ ರೂಪಾಣಿ ಅಪಿ ಅಗ್ರೆ ವಯಂ ಜ್ಞಾಸ್ಯಾಮಃ. ತಸ್ಯ ತ್ರಿಷು ಲಿಂಗೇಷು ಭೇದಃ ಕಥಂ ಭವತಿ ಇತಿ ಅತ್ರ ಸೂಚಯಾಮಿ. ಪುಲ್ಲಿಂಗೇ ಬುದ್ಧಿಮಾನ್, ಸ್ತ್ರೀಲಿಂಗೇ ಬುದ್ಧಿಮತೀ, ಬುದ್ಧಿಮತ್ ಇತಿ ನಪುಂಸಕಲಿಂಗೇ. ಏವಮೇವ ಗುಣವತ್ ಇತಿ ಶಬ್ದಃ ಭವತಿ ಚೇತ್ ಗುಣವಾನ್, ಗುಣವತೀ, ಗುಣವತ್ ಇತಿ ರೂಪಾಣಿ ಭವತಿ. ಅಗ್ರೆ ಮಾಧವರಾಜ ಮಹೋದಯ. ಗುಣವಾನ್, ಗುಣವತಿ, ಗುಣವಾನ್, ಗುಣವತಿ, ಗುಣವತ್, ಗುಣವತ್. ಓಕೆ. ಅತ್ರ ಕಥಂ ಭವತಿ ಗುಣವಾನ್ ಬಾಲಕಃ, ಗುಣವಾನ್ ಪುರುಷಃ, ಗುಣವಾನ್. ಸಮ್ಯಕ್. ಗುಣವತಿ ಇತ್ಯಸ್ಯ? ಗುಣವತಿ ಬಾಲಿಕಾ. ಸಮ್ಯಕ್. ಗುಣವತ್ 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 ಪುಸ್ತಕಂ ಶಕ್ಯತೆ. ಗುಣವತ್ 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 ವಸ್ತ್ರಂ. ಕ್ವಾಲಿಟಿ ಸಮ್ಯಕ್ ಅಸ್ತಿ ಇತಿ ವದಾಮಃ ಖಲು, ವಸ್ತ್ರಸ್ಯ ಕ್ವಾಲಿಟಿ ಸಮ್ಯಕ್ ಅಸ್ತಿ ಇತಿ, ತಥಾ ಗುಣವತ್ ವಸ್ತ್ರಂ ಇತಿ. ಸಮ್ಯಕ್, ಧನ್ಯವಾದಾಃ. ಧನ್ಯವಾದ.
एवं शूरः इति अस्ति. शूरः कः भवति? लक्ष्मी भगिनी वदति वा? शूरः शूरा शूरम्. सम्यक्. तत्र कानिचन उदाहरणं यत्किमपि. शूरः शूरः सैनिकः. सम्यक्. शूरा सैनिकी. शूरं मित्रं. सम्यक्. धन्यवादः. स्त्रीलिङ्ग. इदानीं लिङ्गानुगुणं वयं कथं परिवर्तनं भवति इति ज्ञातवन्तः. अग्रे वचनानुगुणं कथं परिवर्तनं भवति इति पश्यामः. अत्र वाक्यानि पठामः. सुन्दराः तरुणाः तत्र तिष्ठन्ति. क्रूराः मृगाः अरण्ये विहरन्ति. अलसौ बालकौ शीघ्रं शयाते. ग्रन्थालये समीचीनौ ग्रन्थौ स्तः. शूराः सैनिकाः देशं रक्षन्ति. धनिकौ पुरुषौ मिलतः. एवं सर्वत्र तरुणाः इति बहुवचने, प्रथमा विभक्तिः बहुवचने. एवं सुन्दराः इत्यपि प्रथमा बहुवचनं. बालकौ इत्यत्र द्विवचनम् अस्ति, अतः अलसौ इत्यपि द्विवचनं. सैनिकाः इति बहुवचनं. शूराः इत्यपि बहुवचनम्. अत्र तेषां कथं रूपाणि भवन्ति इति अत्र पश्यामः. सुन्दरः सुन्दरौ सुन्दराः. अग्रिमं शिरीषा भगिनी वदति वा? अलसः अलसौ अलसाः. सम्यक्. समीचीनः समीचीनौ समीचीनाः. सम्यक्. शूरः शूरौ शूराः. धनिकः धनिकौ धनिकाः. सम्यक्. उत्तमम्. एवम् अन्येषां शब्दानामपि एवमेव अत्यनुगुणम् अस्माभिः रूपाणि ज्ञातव्यानि भवन्ति. इदानीं पुल्लिङ्गे वयं ज्ञातवन्तः. स्त्रीलिङ्गे कथं भवति? इदानीम् अत्र वाक्यानि पश्यामः चेत् लताः इति आकारान्तस्त्रीलिङ्गशब्दः, प्रथमा विभक्ति, बहुवचनरूपम् अस्ति. अतः दीर्घा इति शब्दस्य प्रथमाविभक्ति बहुवचनरूपं भवति. दीर्घाः. नर्तकी शब्दस्य बहुवचनरूपं नर्तक्यः. अतः सुन्दरी सुन्दर्यौ सुन्दर्यः इति. एवं वचनानुसारं विशेषणस्य परिवर्तनमस्ति. अत्र बालिके इति द्वितीयाविभक्तिः, बुद्धिमती इति वयं ज्ञातवन्तः स्त्रीलिङ्गरूपं. तत्र बुद्धिमती शब्दः ईकारान्तस्त्रीलिङ्गशब्दवत्. यथा गौरीशब्दं यदि वयं पठितवन्तः, गौरी गौर्यौ गौर्यः इति भवति. तथैव यथा भवति तथैव बुद्धिमती बुद्धिमत्यौ बुद्धिमत्यः इति रूपाणि भवन्ति. एवमेव बहुवचने महिलाः सन्तुष्टाः, द्विवचने चतुरे वैद्ये इति. एवं वाक्यानि वयं पठितवन्तः. हिमांशी भगिनी एतेषां रूपाणि वदति वा? यस् मैम्. राम राम. राम राम राम. दीर्घ इत्यस्य वदतु. दीर्घ दीर्घे दीर्घाः. सम्यक्. सुन्दरी सुन्दरी सुन्दर्यो सुन्दर्यः. बुद्धिमती
ಬುದ್ಧಿಮತಿ ಬುದ್ಧಿಮತ್ಯೋ ಬುದ್ಧಿಮತ್ಯಃ ಖಿನ್ನಾ ಇತಿ ಭವತಿ. ಖಿನ್ನಾ ಖಿನ್ನೇ ಖಿನ್ನಾಃ ಸಮ್ಯಕ್. ಸಂತುಷ್ಟಾ ಸಂತುಷ್ಟಾ ಸಂತುಷ್ಟೇ ಸಂತುಷ್ಟಾಃ ಸಮ್ಯಕ್. ಚತುರಾ ಚತುರೇ ಚತುರಾಃ ಉತ್ತಮ. ಏವಂ ಭವಂತಃ ಇದಾನಿಂ ಕಿಂ ಲಿಂಗಂ ಕಿಂ ಇತಿ ಅಭಿಜ್ಞಾತುಂ ಶಕ್ತವಂತಃ. ಉತ್ತಮಂ. ಏವಂ ನಪುಂಸಕಲಿಂಗೇ ಕಥಂ ಭವತಿ ಇತಿ ಪಶ್ಯಾಮಃ. ಏಕರಂ ವಾಕ್ಯಾನಿ ಪಠಾಮಃ. ಸುಜಾತಾ ಭಗಿನಿ ವಾಕ್ಯಂ ಪಠತಿ ವಾ. ವೃಕ್ಷೇ ಸುಂದರಾಣಿ ಪುಷ್ಪಾಣಿ ವಿಕಸಂತಿ. ಸೋ ಸುಂದರಂ ಸುಂದರೇ ಸುಂದರಾಣಿ. ಸಮ್ಯಕ್. ಉದ್ಯಾನೆ ಉತ್ತಮಾನಿ ಸಸ್ಯಾನಿ ವರ್ಧಂತೆ. ಉತ್ತಮಂ ಉತ್ತಮೇ ಉತ್ತಮಾನಿ. ಸಾಧು. ಪಕ್ವಾನಿ ಫಲಾನಿ ಆಪಣೆ ಸಂತಿ. ಪಕ್ವಂ ಪಕ್ವೇ ಪಕ್ವಾನಿ. ಸಮ್ಯಕ್ ಭಗಿನಿ. ಅಹಂ ಅಗ್ರೆ ಅನ್ಯೇಷಾಂ ಅನ್ಯೇಷಾಂ ಅವಕಾಶಃ. ಸರೋಜಾ ಭಗಿನಿ. ಭಗಿನಿ ಅಹಂ ಅಗ್ರಿ ಅಹಂ ಉನ್ನತೇ ಭವನೇ ಪಶ್ಯಾಮಿ. ಉನ್ನತಂ ಉನ್ನತೇ ಉನ್ನತಾನಿ. ನೂತನೇ ವಾಹನೇ ಮಾರ್ಗೇ ಗಚ್ಚತಃ. ನೂತನಂ ನೂತನೇ ನೂತನಾನಿ. ಸಹ ಛಿದ್ರಾಣಿ ವಸ್ತ್ರಾಣಿ ನ ಧರತಿ. ಛಿದ್ರಂ ಛಿದ್ರೇ ಛಿದ್ರಾಣಿ. ಛಿದ್ರಾಣಿ ಮೀನ್ಸ್ ಛಿದ್ರಾಣಿ ಮೀನ್ಸ್ ವಸ್ತ್ರಂ ಛಿನ್ನಂ ಕಿಂ ಟಾನ್ ಕ್ಲಾತ್. ಸಮ್ಯಕ್ ಧನ್ಯವಾದಃ. ಏವಂ ಸ್ತ್ರೀಲಿಂಗೇ ಪುಲ್ಲಿಂಗೇ ನಪುಂಸಕಲಿಂಗೇ ಕಥಂ ವಚನಾನುಗುಣಂ ವಿಶೇಷಣಾನಾಂ ಪರಿವರ್ತನಂ ಭವತಿ ಇತಿ ಜ್ಞಾತವಂತಃ. ಇದಂ ಕಿಂ ಯಲ್ಲಿಂಗಂ ಯದ್ವಚನಂ ಯಾಚ ವಿಭಕ್ತಿಃ ವಿಭಕ್ತ್ಯನುಗುಣಂ ಕಥಂ ಇತಿ ಪಶ್ಯಾಮಃ. ಆದೌ ಅತ್ರ ಶಬ್ದಂ ಪಶ್ಯಾಮಃ. ಯಥಾ ಉತ್ತಮ ಇತಿ ವಿಶೇಷಣಂ ಅಸ್ತಿ. ರಾಮಶಬ್ದಃ ಯಥಾ ಭವತಿ ತಥೈವ ಉತ್ತಮ ಶಬ್ದಸ್ಯಾಪಿ ಪುಲ್ಲಿಂಗರೂಪಂ ಏವಂ ಭವತಿ. ಉತ್ತಮಃ ಬಾಲಕಃ ಪಠತಿ. ಶಿಕ್ಷಿಕಾ ಉತ್ತಮಂ ಬಾಲಕಂ ಆಹ್ವಯತಿ. ಉತ್ತಮೇನ ಮಾರ್ಗೇಣ ಜೀವನಂ ಸಫಲಂ ಭವತಿ. ಉತ್ತಮಾಯ ಛಾತ್ರಾಯ ಪಾರಿತೋಷಕಂ ದೀಯತೆ. ಉತ್ತಮಾತ್ ಗುರೋಃ ಅಧ್ಯಯನಂ ಕರೋಮಿ. ಉತ್ತಮಸ್ಯ ಗಣಸ್ಯ ನಾಮ ರಾಮಃ. ಉತ್ತಮೇ ಜನೇ ಸದ್ಗುಣಾಃ ಸಂತಿ. ಏವಂ ಕೇವಲಂ ಮಯಾ ಏಕವಚನೆ ವಾಕ್ಯಾನಿ ದರ್ಶಿತಾನಿ. ಏವಮೇವ ದ್ವಿವಚನೆ ಬಹುವಚನೆ ಅಪಿ ವಾಕ್ಯಾನಿ ಕರ್ತುಂ ಶಕ್ನುಮಃ. ಉದಾಹರಣಾರ್ಥಂ ಕಾನಿಚನ ವಾಕ್ಯಾನಿ ವದಾಮಿ. ಉತ್ತಮಃ ಬಾಲಕಃ ಪಠತಿ. ಉತ್ತಮೌ ಬಾಲಕೌ ಪಠತಃ. ಉತ್ತಮಾಃ ಬಾಲಕಾಃ ಪಠಂತಿ. ಶಿಕ್ಷಿಕಾ ಉತ್ತಮಂ ಬಾಲಕಂ ಆಹ್ವಯತಿ. ಶಿಕ್ಷಿಕಾ
ಉತ್ತಮೌ ಬಾಲಕೌ ಆಹ್ವಯತಿ. ಉತ್ತಮಾನ್ ಬಾಲಕಾನ್ ಆಹ್ವಯತಿ. ಏವಂ ಉತ್ತಮೇನ ಮಾರ್ಗೇಣ, ಉತ್ತಮಾಭ್ಯಾಂ ಮಾರ್ಗಾಭ್ಯಾಂ, ಉತ್ತಮೈಹಿ ಮಾರ್ಗೈಹಿ. ಚತುರ್ಥಿ ಪಂಚಮಿ ವಿಭಕ್ತ್ಯೋ ಸಮಾನಂ ಭವತಿ. ದ್ವಿವಚನ ರೂಪಾಣಿ ಸಮಾನಂ, ದ್ವಿವಚನ ಬಹುವಚನ ರೂಪಾಣಿ ಸಮಾನಾನಿ ಭವಂತಿ. ಉತ್ತಮಾಭ್ಯಾಂ ಛಾತ್ರಾಭ್ಯಾಂ, ಉತ್ತಮೇಭ್ಯಃ ಛಾತ್ರೇಭ್ಯಃ, ಉತ್ತಮಾಭ್ಯಾಂ ಗುರುಭ್ಯಾಂ, ಉತ್ತಮೇಭ್ಯಃ ಗುರುಭ್ಯಃ, ಉತ್ತಮಸ್ಯ ಗಣಸ್ಯ, ಉತ್ತಮಯೋ ಗಣಯೋಃ, ಉತ್ತಮಾನಾಂ ಗಣಾನಾಂ, ಉತ್ತಮೇ ಜನೇ ಉತ್ತಮಯೋಃ ಜನಯೋಃ, ಉತ್ತಮೇಷು ಜನೇಷು ಇತಿ. ಏವಂ ರೂಪಾಣಿ ಭವಂತಿ. ಭವಂತಃ ಅಭ್ಯಾಸಾರ್ಥಂ ಅನ್ಯದ್ ವಿಶೇಷಣ ವಿಶೇಷಣಪದಂ ಸ್ವೀಕರ್ತುಂ ಶಕ್ನುವಂತಿ. ಯಥಾ ಸುಂದರಃ, ಕೃಶಃ, ದೀರ್ಘಃ, ಸ್ಥೂಲಃ, ವಿನಯಶೀಲಃ ಇತ್ಯಾದಿ ಶಬ್ದಾನ್ ಸ್ವೀಕೃತ್ಯ ತಸ್ಯ ತ್ರಿಷು ಲಿಂಗೇಷು ವಚನೇಷು ವಿಭಕ್ತಿಷು ಕಥಂ ರೂಪಾಣಿ ಭವಂತಿ ಇತಿ ಅಭ್ಯಾಸಂ ಕರ್ತುಂ ಶಕ್ನುವಂತಿ. ಪ್ರಶ್ನಾಃ ಸಂತಿ ವಾ? ಕ್ಷಣ, ಅತ್ರ ಆದೌ ಆಗತಾನ್ ಪ್ರಶ್ನಾನ್ ಕರೋಮಿ. ಪ್ರತಿವಾರಂ ಏವಂ ಸರ್ವೇಷಾಂ ಅವಕಾಶಃ ಭವತಿ, ತದರ್ಥಂ ಭೀತಿಃ ಮಾಸ್ತು. ಯೇ ಬಹುಧಾ ಹಸ್ತಂ ಉತ್ತೋಲಯಂತಿ, ಹಸ್ತಂ ವೆನ್ ಯು ರೇಸ್ ಯುವರ್ ಹ್ಯಾಂಡ್ ದೆನ್ ಯು ವಿಲ್ ಗೆಟ್ ಚಾನ್ಸ್ ಟು ಸ್ಪೀಕ್ ಔರ್ ರಿಸೈಟ್ ಎನಿಥಿಂಗ್. ಅತಃ ಸರ್ವೇಷಾಮಪಿ ಅವಕಾಶಃ ಭವತು ಇತಿ ಮಮ ನಿವೇದನಂ. ಅತಃ ಯೇ ಅವಕಾಶಂ ಪ್ರಾಪ್ತವಂತಃ ವಾರಂ ವಾರಂ ಹಸ್ತಂ ನ ಉತ್ತೋಲಯಂತು ಇತ್ಯಪಿ ನಿವೇದನ. ಹೌ ಟು ಅನ್ಮ್ಯೂಟ್, ನಾಟ್ ಸೀಯಿಂಗ್ ಮ್ಯೂಟ್ ಆಪ್ಷನ್. ಯದಾ ಅವಕಾಶಂ ದದಾಮಿ ತದಾ ಭವಂತಃ ಏಕಂ ನೋಟಿಫಿಕೇಶನ್ ಪ್ರಾಪ್ನುವಂತಿ. ಯು ವಿಲ್ ಗೆಟ್ ನೋಟಿಫಿಕೇಶನ್, ದೆನ್ ಯು ಕ್ಯಾನ್ ಅನ್ಮ್ಯೂಟ್. ವಾಟ್ಸಪ್ ಗ್ರೂಪ್ ಲಿಂಕ್ ಪ್ರಾಯ ಅತ್ರ ದತ್ತಂ ಇತಿ ಮನ್ಯೆ, ಚಾಟ್ ಮಧ್ಯೆ ವರ್ತತೆ ಭಗಿನಿ. ವಾಟ್ಸಪ್ ಗ್ರೂಪ್ ಗ್ರೂಪ್ ಲಿಂಕ್ ಈಸ್ ಅವೈಲೇಬಲ್ ದೇರ್, ಪ್ಲೀಸ್ ಚೆಕ್ ದ ಚಾಟ್. ಅಸ್ತು, ಆಂಗ್ಲಭಾಷಾಯಾಮಪಿ ಕಿಂ ಎಕ್ಸ್ಪ್ಲನೇಷನ್ ಅಪೇಕ್ಷತೆ ಇತಿ ಕೇಷಾಂಚಿತ್ ಪ್ರಶ್ನ ಅಪೇಕ್ಷಾ ಅಸ್ತಿ. ಯಥಾಶಕ್ತಿ ಆಂಗ್ಲಭಾಷಾಯಾಂ ನ್ಯೂನಂ ಏವ ಅಸ್ತಿ, ಯಥಾ 80-20% ಇತಿ, 20% ಇನ್ ಇಂಗ್ಲಿಷ್. ಸೊ ವಿಲ್ ಟ್ರೈ ಅಂಡ್ ವಿಲ್ ಟ್ರೈ ಟು ಅಂಡರ್ಸ್ಟ್ಯಾಂಡ್ ಇನ್ ಸ್ಯಾನ್ಸ್ಕ್ರಿಟ್ ಅಂಡ್ ವಿಲ್ ಟ್ರೈ ಟು ಸ್ಪೀಕ್ ಇನ್ ಸ್ಯಾನ್ಸ್ಕ್ರಿಟ್. ಸೊ ಎನಿವೆ ಐ ವಿಲ್ ಎಕ್ಸ್ಪ್ಲೈನ್, ನೋ ಪ್ರಾಬ್ಲಮ್. ಎಸ್, once we finish the one part, for example if we are studying now bhasha visheshana visheshana bhava vishesha vishesha bhava, once we finish vishesha visheshana bhava we will have one exercise that may be like test wise, or we will have exercise during the class like that. Exercise will be there, exercise will be there and test will be there. And sometimes you will have subjective type questions, because in exam you have to write, you will not get any multi MCQ questions there. So you will have subjective type of questions, but we will provide the key answer, we will upload the key answer. According to you can evaluate yourself. So khinna means sad, asantosh, yes, bhavati, meaning of khinna, sad. Yes, for only for participants
chat and raise hand, QA section is only available. So whenever you have any questions, you can put it in the QA section. Once the last 10 or 5 minutes will be for QA session, there you will get the answer. So you can, whenever you have doubts, you can put it in QA session. So the WhatsApp group link is, put it in the chat, please check. So for Vyavaharika Shabdavali, I will not explain during the class, just I will provide a list of the Vyavaharika Shabdavali. Sometimes they ask in the exam, what is the meaning of this word, like that. So those will be given as a given in one PPT, one PDF in the course material. Textbook, you should get it from Sanskrita Bharati center only. We will not provide textbook. As in Pravesha, we have exercise class separately, but here we will have Abhyasa Varga during the lesson class only. So for that, if requires, we will conduct according whatever it is required. So not separate Abhyasa Varga there, here. So class will be on Wednesday and Friday. Timings, morning 6:30 to 7:30 IST. So what are next to be brought? So if you have got already the textbook, the lessons will be there only. If you don't have textbook, please contact Samskrita Bharati. You will get text from there only. According to the syllabus of Parichaya, we will explain, we will do the Pariksha Sajjata Varga here. So sometimes we may not follow the exact pattern of the Parichaya. So there are, so as you are seeing here, 12 sections are there. So we will complete first Bhasha Abhyasa from all the lessons, and we will next we will go to the next part. Like that we will go. So according to the lesson, it will not be here. Exercises, we don't have particular day for the exercise. After finishing one section, we will have exercise classes. Name of the book, the textbook is Parichaya. So almost some of the similar questions also I have answered here. So when you come to class, means next Wednesday, you will have to recite Akaranta Shabda, Akaranta Pullinga and Napumsakalinga Shabda, and Akaranta Strilinga, Pathu and Vandadhatu. You should be come practice for all the Shabdas and Dhatu Rupas, and we will learn next Shabdas and Dhatu Rupas in the next class. So, Dhanyavadaha, Ram Ram Ram.